विश्वं विष्णुर्व षट्कारो भूतभव्य भवत्प्रभुः भूतकृदुद्भृदावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नरसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतादिनिर्धिर्व्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयम्भुः शम्भुरदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्मः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतदर्णः प्रभूतसत्रिक कुबधां पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुतमो दुराधर्षः कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शरं विश्वरेतः प्रजाभवः अह स्वत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वर्षाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा स्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा प्रभुर्विश्वशयोनिः शुचिश्रवः अमृतः शाश्वत स्थाणुर्वराहरोहो महातपः सर्वज्ञः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविद्दिव्याङ्गो वेदाङ्गे वेदवितः कविः लोकाध्यक्षः शूराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रष्टं चतुर्भुजः भ्राजिष्णुभोर्जनं भोक्ता सहिष्णुर्जगदाद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रसुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रह सर्गो धर्मात्मा नियमो यमः वैद्यो वैद्यः सदा योगी विरहा माधवो मधुः अतीन्द्रियो महामायो महाउत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः। श्रीमान् मे आत्मा महाद्रिद्रक्। महेश्वासो महिभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः। मरीचिर्दमनो हंसः सुपूर्णो भुजगोतमः। हिरण्यनाभ सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमानस्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो अनिमिषः स्त्रग्विवाचस्पतिरुदारधिः। अग्रणीर्ग्रामणिः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः। अह सर्वन्तको वह्निः अनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः। सत्कर्ता सकृतः साधुः जह्नुः नारायणो नरः। असङ्ख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृतशुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नेकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजः तेजोधुतेधरः प्रकाश आत्मा प्रतापनः। ऋद्धिः स्पष्टाक्षरो मन्त्रः चन्द्राक्षुः भास्करधुतिः। अमृतांशुद्भवो भानुः शश्बिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधरं पराक्रमः। भूतभव्य भवतनाथः पवनः पावनो अनलः। कामः कामकृत कान्तः कामः कामप्रदः प्रभुः। युगादिकृत युगावर्तो नेकमायो महाशनः। अदृश्यो व्यक्तव्यरूपश्च सहस्राजितः अनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत कर्ता विश्वबाहु महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपां निधिरधिष्ठानम् अप्रमतः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहन। वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः सतावर्तः पदं निभीक्षणः पद्मनाभो अरविन्दाक्षः पदं गर्भः शरीरभृत् महर्धि वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षण लक्षणयो लक्ष्मीवान् समिन्तिजयः विक्षरो रोहितो मार्गो हेतुः दामोदरः सह महीधरो महाभागो वेगवान् अमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररद्वि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नेयो अनयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्म विद्युत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणुः प्रमाणं बीजं वयम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्वीर्णः स्थविष्ठो अभूधर्मयूपो महामखः नक्षत्रनेमिः नक्षत्रेक्षमः अक्षामः समीहन यज्ञ ईजो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नेकात्मानेककरं कृत वत्सरो वत्सलो वत्सिरत्नगर्भो धनेश्वरः धर्मगुप् धर्मकृत् धर्मी सदसदक्षरम् अक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपति गोपता ज्ञानगम्यः पुरातनः शरीरभूतभृदोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजित् पुरुषतमः विनयो जयः सत्यसन्धो दाशार्ह सात्वन्तापतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः। अभ्योनिधिरन्तात्मा महोदधिशयो अन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्कृत महावराहो गोविन्दः सुषेणः कनकागदी गुह्यो गम्भीरो गहनो गुप्तचक्र गदाधरः वेधाः स्वाङ्गोजितः कृष्णो दृढः शङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसतमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविः सपृक् सर्वदृक् व्यासो वाचस्पतिः आयो निजः त्रिसामा सामगः सामनिर्वाणं भेजसं भिषक् संन्यासकृत क्षमः शान्तो निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः सस्रष्टा कुमुदः कुवलेशयः गोहितो गोपति गोपता वृषभासो वृषप्रियः अनिवर्ति निवृतात्मा संक्षेपता क्षेमकृत शिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमन्तावरः श्रीदः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रः स्वक्षः स्वङ्गः सतानन्दो नन्दीर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतः चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतीर्थः प्रद्युम्नोमितविक्रमः कालमेमिनिहावीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देशव्यपूर्विष्णुः वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्माकृत ब्रह्मा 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 विवर्धनः ब्रह्माविद् ब्राह्मणो ब्राह्मी ब्रह्माज्ञो ब्रह्माणप्रिय महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यः स्तवप्रिय स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूर्यिता पुण्यः पुण्यकीर्तिनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो। वसुर्वसुमना हविः सद्गतिः सकृतिः सता सद्भुतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवः सर्वसुनिलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अथापराजितः विश्वमूर्ति महामूर्तिः दीप्तमूर्तिः अमूर्तिमान् अनेकमूर्तिर्व्यक्तः एकोऽनेकः सवः कः किं यत् तत् पदमनुत्तमम्। लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः सुवर्णो वर्णो हेमाङ्गो वरागः चन्दनाङ्गदी विरहाविषमः शून्यो घृताशीर अमानि मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजवृषो धुत्तेधरः सर्वशस्त्रभृतां वरः प्रगहो निगृहो व्यग्रहो नेकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तो अनिवृतात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सन्तोतुस्तं वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभयः सर्ववाङ्गीश्रवेश्वरः महाहन्दो महागर्तो महाभूतो महानिदः कुमुदः कुन्दरः कुन्दः प्रजन्यः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभ सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो आदुम्बरो अश्वत्थः चाणुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिर्नघो अचिन्तयो अभयकृतः भयनाशनः अणुः बृहत्कृशः स्थूलो गुणभृनिर्गुणो महान् अधृतः सवधृतः सवाशयः प्रागवंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षां सुपूर्णो वायुवाहन धनुर्धरो धनुर्वेदो दण्डो दमीयता दमः अपराजितः सर्वसहो नियतां नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः। प्रियार्हो अर्ह प्रियकृतप्रीतिवर्धनः। विहाय सङ्गतिर्ज्योतिः सुरुचितर्हूतभुग्विभुः। रविविरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नेकजोऽग्रजः। अनिर्वीणः सदामर्षि लोकधिष्ठानमद्भुतः। सनात सनातनतमः कपिलः कपिरवयः। स्वस्तिदः स्वस्कृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरोद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दशः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः। विद्वतमो वीतभय पुण्यश्रवणकीर्तनः। उतारणो दुष्कृतिः पुण्यो दुःश्वासप्रसन्नाशनः। विरहारक्षण सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्रीः जितमन्युः भयापः। चतुरक्षो गम्भीरात्मा विदिशो व्यादिशो दिशः। अनार्दिर्भूर्भवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिः भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। उधर्वगः स्थपताचारः प्राणदः प्रणव पणः। प्रमाण प्राणनिलय प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्विदेकात्मा जन्म मृत्यु जरातिगः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपति यज्वा यज्ञाङ्गो यज्ञवाहन। यज्ञभृत यज्ञकृत यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृत यज्ञगुहां मन्मनाद एव च। आत्मयोनिः सव्यं जातो वैखानः सामगायनः। देवकीनन्दनः स्पष्टाक्षितिसः पापनाशनः। शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभयः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नमः इति। वनमाली गदी शार्गी शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुः वासुदेवो अभिरक्षतु।